रघु महोदय भवान् वदतु महोदय। एकः अहितुण्डिकः। आमाम् एकः नगरे एकः अहितुण्डिकः आसीत्। सः सर्पान् गृहीत्वा जीवनं करोति। एकदा सः एकं सर्पं गृहीतवान्। सर्पं पेटिकायां स्थापितवान्। सर्पस्य प्रदर्शनं कृतवान्, जीवनं कृतवान्। एकदा सः अन्यं ग्रामं गतवान्। तस्य पत्नी पुत्राः सह अन्यं ग्रामं गतवन्तः। 5 दिनानि गतानि। सर्पः पेटिकायां एव बद्धः अस्ति। सर्पस्य तीव्र बुभुक्षा आसीत्। सर्पः पेटिकातः बहिः आगन्तुं प्रयत्नं कृतवान्, किन्तु न शक्नवान्। तदा सः सर्पः दुःखितः आसीत्। तत्र एक मूषकः आगतवान्। मूषकः पेटिकां दृष्टवान्। सः चिन्तयति, पेटिकायां भक्षणानि भवेयुः इति। सः एकं रन्ध्रं कृतवान्। पेटिकायां प्रवेशं कृतवान्। सः सर्पस्य मुखेन एव पतितवान्। सर्पः मूषकं खादितवान्। तेन रन्ध्रेण बहिः आगतवान्। अहो सर्पस्य सौभाग्यम्, अहो मूषकस्य दौर्भाग्यम्। उत्तमं, सम्यक्। द्वित्र परिष्कार अंशान् मात्रं वदामि। वदतु। भवान् म्यूट् करोतु जि। वदामि। आरम्भे एकः नगरे इति आरम्भं कृतवान् इति मन्ये। एकस्मिन् नगरे इति भवति। नगरे सप्तमी, एकस्मिन् नगरे इति भवेत् आरम्भः। अनन्तरं तस्य पत्नी पुत्राः च तेन सह गतवन्तः। पत्नी पुत्राः च, सह नास्ति, पुत्राः च तेन सह गतवन्तः इति भवति। अनन्तरं सः पेटिकातः बहिः आगन्तुं प्रयत्नं कृतवान्, किन्तु न शक्तवान्। भवान् शक्नवान् इति वा अन्यत् किमपि उक्तवान् वा इति मन्ये, तथा अहं श्रुतवान्। शक्तवान्। अनन्तरं सः पेटिकायाः अन्तः
पेटिकायाः अन्तः प्रविष्टवान् इति भवति भवतु। पेटिकायाः अन्तः प्रविष्टवान्, पेटिकायां प्रवेशं कृतवान् इति उक्तवान्। पेटिकायां प्रवेशं कृतवान्, पेटिकां प्रविष्टवान्, पेटिकायाः एवं भवतु, पेटिकायाः अन्तः प्रविष्टवान् अथवा पेटिकां प्रविष्टवान् पर्याप्तं। पेटिकां प्रविष्टवान् तदपि पर्याप्तम्। अनन्तरं सः सर्पस्य मुखे एव पतितवान्, मुखेन मास्तु, मुखे पतितवान्, मुखेन चेत् एक तेन द्वारा इति अर्थः। तो अत्र मुखे एव पतितवान्। अन्यत् सर्वं सम्यक् महोदय, उत्तमं, सम्यक्। अन्य निधि महोदय भवती वक्तुम् इच्छति वा, वदति वा? आं महोदय। समानकथाम् एकवारं वदतु। अस्तु। एकः अहितुण्डिकः आसीत्। सः सर्पान् गृहीत्वा जीवनं करोति स्म, कृतवान्। एकदा सः एकं सर्पं गृहीतवान्। सः तं एकस्यां पेटिकायां स्थापितवान्। सः प्रतिदिनं तस्य प्रदर्शनं करोति स्म, जीवनं कृतवान्। एकदा अहितुण्डिकः एकम् अन्यं ग्रामं गतवान्। तस्य पत्नी पुत्राः च तेन सह गतवन्तः। 5 दिनानि गतानि। सर्पः पेटिकायाम् एव बद्धः आसीत्। सर्पस्य महती बुभुक्षा आसीत्। सर्पः पेटिकातः बहिः आगन्तुं प्रयत्नं कृतवान्, किन्तु न शक्तवान्। सः बहु दुःखितः अभवत्। तदा तत्र एकः मूषकः आगतवान्। सः पेटिकां दृष्टवान्। सः चिन्तितवान्, पेटिकायां भक्ष्याणि सन्ति इति। सः रन्ध्रं कृत्वा पेटिकायाम् अन्तः प्रविष्टवान्। मूषकः सर्पस्य मुखे एव पतितवान्। सर्पः मूषकं खादितवान्। तेन रन्ध्रेण एव बहिः आगतवान्। अहो, सर्पस्य सौभाग्यं, मूषकस्य दौर्भाग्यम्। उत्तमं, सम्यक्। तद् आरम्भे सर्पं गृहीतवान्, पेटिकायां स्थापितवान्, प्रतिदिनं सर्पस्य प्रदर्शनं कृतवान्, जीवनं कृतवान्। द्वयमपि कृतवान् इति भवति चेत् श्रोतुं सम्यक् भवति। करोति स्म, कृतवान् चेत् सम्यक् न भवति, समानपदं भवतु। पेटिकायाः अन्तः इति वदतु। पेटिकायाः अन्तः प्रविष्टवान् एवं वदति। पेटिकायां मास्तु, पेटिकायाः अन्तः, पेटिकायाः वामतः, पेटिकायाः दक्षिणतः, सर्वत्र षष्ठी भवतु। यदा बहिः भवति तदा मात्रं पेटिकायाः, तदपि पेटिकायाः किन्तु पञ्चमी, अन्यत् सर्वं षष्ठी एव भवतु। अन्यत् सर्वं सम्यक्, उत्तमम्। सुधा महोदय, भवती अग्रिमां कथां वक्तुं शक्नोति वा? अर्धं यावत् अहं पाठितवान् तावत्। सागरः इति चाणक्यः कथा। चाणक्य वा? तद् अहं न पाठितवान्। हरि ओम्। सागरः इति एकः कथा। ओके। सागरः एकः राजः आसीत्। तस्य पत्नीद्वयम् आसीत्, किन्तु एकः पुत्रः अपि न आसीत्। सागरः दुःखितः अभवत्।
एकदा सगरः मुनिवरं सेवितवान्। मुनिवरः सन्तुष्टः अभवत्। मुनिवरः सगरम् एकं वरं दत्तवान्। तेन कारणेन सगरस्य ज्येष्ठपत्नी एकं पुत्रं प्राप्तवती। तस्य नाम असमञ्जः। सः बहु दुष्टः आसीत्। कनिष्ठपत्नी 6000 60,000 पुत्रान् प्राप्तवती। असमञ्जः नगरस्य बालकान् जले क्षिप्तवान्। तस्य मरणं दृष्ट्वा हसितवान्। तावदेव उक्तवान् किल? अस्तु, सम्यक्। फिनिश् or no? पर्याप्तं पर्याप्तम्। अहं तावत् पर्यन्तमेव पाठितवान्। अस्तु, उत्तमं। भवती म्यूट् करोतु। उत्तमम्। आरम्भे लघु लघु परिष्काराः भवन्ति। पूर्वं सगरः इति एकः महाराजः आसीत्। महाराजः वदतु, नो चेत् राजा वदतु। राजः इति मास्तु। महाराजः अथवा राजा। एकः महाराजः आसीत्। महाराजः चेत् रामः इव भवति। रामः महाराजः इति समानविभक्तिः भवति। अनन्तरं सः सगरस्य कृते वरं दत्तवान्। मुनिः सगरं वरं दत्तवान्, सगरस्य कृते अथवा सगराय। यदा ददाति इति पदं भवति, ददाति वा दत्तवान् वा किमपि भवति चेत् यस्य कृते दद्मः तद् चतुर्थी विभक्तिः भवति। सगरस्य कृते अथवा सगराय किं दत्तवान्? वरं दत्तवान्। तत् मात्रं द्वितीया। यत् दद्मः तत् द्वितीया। यस्य कृते दद्मः सः चतुर्थी। 60,000 तद् सम्यक् उक्तवती अग्रे। सः विनोदार्थं नगरस्य बालकान् जले क्षिप्तवान् अथवा क्षिपति स्म। तेषां मरणं दृष्ट्वा, अधिकबालकान् क्षिप्तवान्, अतः बहुवचनं। तस्य मरणं चेत् एकः एव भवति, अतः तेषां मरणं दृष्ट्वा हसितवान् इति वक्तव्यम्। अन्य कोऽपि वक्तुं शक्नोति वा? एतदेव अर्थम्। मैथिली महोदय वक्तुं शक्नोति वा अर्थम्? आम् महोदय। पूर्वं सगरः नाम एकः महाराजः आसीत्। तस्य पत्नीद्वयम् आसीत्, किन्तु एकः पुत्रः अपि न आसीत्। अतः सगरः दुःखितः अभवत्। सगरः एकं मुनिवरं सेवितवान्। मुनिवरः सन्तुष्टः अभवत्। सः मुनिवरस्य कृते वरं दत्तवान्। तेन कारणेन सगरस्य ज्येष्ठपत्नी एकं पुत्रं प्राप्तवती। तस्य नाम असमञ्जः। कनिष्ठपत्नी 60,000 पुत्रान् प्राप्तवती। कालः अतीतः, सगरस्य पुत्राः वर्धन्ते स्म। असमञ्जः महान् दुष्टः आसीत्। सः विनोदार्थं नगरस्य अन्यं बालकान् जले क्षिप्तवान्। तेषां मरणं दृष्ट्वा हसितवान्। उत्तमं, सम्यक्। भवती म्यूट् करोतु। तत्र मुनिवरः सन्तुष्टः, प्रथमतः सन्तुष्टः आसीत् अथवा अभवत्। तत् यदा आरम्भे संस्कृतस्य एकश्लोकं वदामः, तत्र संस्कृतस्य, केचन जनाः संस्कृतस्य इति वदन्ति,
संस्कृतस्य प्रथमत तदपि किञ्चित् जागरूकतया वक्तव्यम्। अन्यत् सर्वं सम्यक्। अस्तु, इदानीं वयम् अग्रे गच्छामः। तेषां मरणं दृष्ट्वा हसितवान् तावत् अभवत्। अग्रे नगरस्य जनाः दुःखिताः आसन्। नगरस्य जनाः दुःखिताः, सगरः दुःखितः, जनाः दुःखिताः आसन् अथवा दुःखम् अनुभवन्ति। नगरस्य जनाः दुःखम् अनुभवन्ति, किमपि भवतु, दुःखम् अनुभूतवन्तः भूतकालं चेत्। अत्र कथा एव मुख्यं, सम्पूर्णं वर्तमानकाले अथवा सम्पूर्णं भूतकाले भवतु, तद्विषये अधिकचिन्तां मा कुर्वन्तु। नगरस्य जनाः दुःखिताः आसन्। ते जनाः सगरस्य समीपम् आगतवन्तः। ते सगरस्य समीपम् आगतवन्तः। असमञ्जस्य दुराचारम् उक्तवन्तः। असमञ्जस्य दुराचारम्, असमीचीन कार्यं करोति किल, तदेव दुराचारम्। असमञ्जस्य दुराचारम् उक्तवन्तः। किम्, सगरम् उक्तवन्तः, सगराय उक्तवन्तः। तद् द्वितीया अपि भवति, चतुर्थी अपि भवति। अहं रामं वदामि अपि शुद्धम्, अहं रामाय वदामि तदपि शुद्धं। प्रायः 99% रामम् इति एव वदन्ति, द्वितीया एव भवतु इति वदन्ति। अतः ग्रामजनाः सगरम् असमञ्जस्य दुराचारम् उक्तवन्तः। तदा द्वितीयावृत्ति द्विवारम् आगच्छति। अहं रामं कथां वदामि, अहं कथां वदामि, तत्रापि कथा द्वितीया। अहं रामं वदामि, तदपि द्वितीया। अहं रामं कथां वदामि, द्वितीया विभक्ति द्वयं भवति। चिन्ता नास्ति, भवतु। नगरस्य जनाः सगरम् असमञ्जस्य दुराचारम् उक्तवन्तः अभवत्। उक्त्वा ते गतवन्तः। इदानीम् अस्माकं सगरः अस्ति किल, सगरः किं करोति, सगरः तस्य सचिवान्, सचिवान् इत्युक्ते मन्त्रिणः, मन्त्री इति पदं प्रसिद्धं, किन्तु तद् अन्य हलन्तशब्दः। सचिवः चेत् अजन्तशब्दः, रामः इव भवति। अतः सचिवः इति पदं सरलं भवति। सचिवः द्वितीया बहुवचनं सचिवान्, सः सगरः तस्य सचिवान् आहूतवान्, आहूतवान् किम्, एकं मेलनं कृतवान् इत्येव तात्पर्यम्। आहूतवान्, असमञ्जस्य विषयम् उक्तवान् च, असमञ्जस्य विषयम् उक्तवान्। एकक्षणम्। क्षम्यताम्। असमञ्जस्य विषयम् उक्तवान्। अनन्तरम् उक्त्वा किं करोति, सः सचिवान् पृष्टवान्, सः सचिवान् पृष्टवान्, इदानीं मया किं करणीयम्, इदानीं मया किं करणीयं, मया करणीयं, तृतीया विभक्ति, एतत् कर्मणि प्रयोगः, मया किं करणीयम् इति। तावत् पर्यन्तं भवतु। पुनः वदामि, नगरस्य जनाः दुःखिताः आसन्। ते सगरस्य समीपं गतवन्तः। ते असमञ्जस्य दुराचारम् उक्तवन्तः। अग्रे सचिवः, सगरः सचिवान् आहूतवान्, असमञ्जस्य विषयम् उक्तवान् च। सः सचिवान् पृष्टवान्, इदानीं मया किं करणीयम् इति। भवन्तः एव चिन्तयित्वा वदन्तु इति अर्थे। अस्तु, तावदेव। इदानीं रघुमहोदय, अहं वदामि, भवान् कृपया अनुवदतु। नगरस्य जनाः दुःखिताः आसन्। नगरस्य जनाः दुःखिताः आसन्। ते सगरस्य समीपं गतवन्तः। ते
सगरस्य समीपं गतवन्तः। ते असमञ्जस्य दुराचारम् उक्तवन्तः। ते असमञ्जस्य दुराचारम् उक्तवन्तः। सगरः सचिवान् आहूतवान्। सगरः सचिवान् आहूतवान्। असमञ्जस्य विषयम् उक्तवान्। असमञ्जस्य विषयम् उक्तवान्। सगरः सचिवान् पृष्टवान्। सगरः सचिवान् पृष्टवान्। इदानीं मया किं करणीयम् इति। इदानीं मया किं करणीयम् इति। उत्तमं, सम्यक्, उत्तमम्। अग्रे लक्ष्मी महोदय अस्ति वा? वदामि भवती अनुवदतु। नगरस्य जनाः दुःखम् अनुभवन्ति। नगरस्य जनाः दुःखम् अनुभवन्ति। ते सगरस्य समीपं गतवन्तः। ते सगरस्य समीपं गतवन्तः। ते सगरम् असमञ्जस्य दुराचारं निवेदितवन्तः। ते सगरम् असमञ्जस्य दुराचारं निवेदितवन्तः। निवेदितवन्तः इति उक्तवन्तः इति एव तात्पर्यम्। उक्तवन्तः एव भवतु। इदानीं मम एकः भ्रमः भवति। उक्तवन्तः। उक्तवन्तः भवतु, अस्तु। सगरः सचिवान् आहूतवान्। सगरः सचिवान् आहूतवान्। सचिवान् एव, सचिवान् आहूतवान्। उत्तमम्, आहूतवान्। असमञ्जस्य विषयम् उक्तवान् च। असमञ्जस्य विषयम् उक्तवान् च। एतत् एकवाक्यमेव। सगरः सचिवान् आहूतवान्, असमञ्जस्य विषयम् उक्तवान् च, फुल् स्टाप्, एवं भवति। तत्र कर्तृपदं सब्जेक्ट् एव नास्ति चेत् तत् पूर्णवाक्यं नास्ति। अतः पूर्ववाक्येन सह एव योजयामः। एतदेव विषयः। अस्तु, सः सचिवान् पृष्टवान्। सः सचिवान् पृष्टवान्। इदानीं मया किं करणीयम् इति। इदानीं मया किं करणीयम् इति। उत्तमं, सम्यक्। अस्तु, अग्रे गायत्री महोदये, भवती वक्तुं शक्नोति वा? अन्म्यूट् करोतु। प्रयत्नं करोमि महोदय। करोतु। नगरस्य जनाः दुःखितः अभवन्। ते सः पुत्रस्य विषयम् उक्तवान्। सः तं पृष्टवान्, मया किं करणीयम् इति। सः तान् पृष्टवान्। तान् सचिवान् किल बहुवचनं। सः तान् पृष्टवान्, मया किं करणीयम्। उत्तमं, सम्यक्। अग्रे निधि महोदय, भवती वदति वा? आं महोदय, प्रयत्नं करोमि। नगरस्य जनाः दुःखम् अनुभवन्ति। ते सगरस्य समीपं गतवन्तः। ते सगरम् उक्तवन्तः। ते असमञ्जस्य दुराचारं सगरम् उक्तवन्तः। सगरः तस्य सचिवान् आहूतवान्। सचिवस्य विषयम् उक्तवान् च।
असमञ्जस्य विषयम् उक्तवान्। असमञ्जस्य विषयम् उक्तवान्। अं, तान् पृष्टवान्, सः तान् पृष्टवान्, इदानीं मया किं करणीयम् इति। उत्तमं, सम्यक् अस्ति। अग्रे सचिवाः सगरम् उक्तवन्तः, भवान् भवतः पुत्रं राज्यतः प्रेषयतु। राज्यतः प्रेषयतु, प्रेषयतु स्थाने अन्यपदं भवति, निष्कासयतु। निष्कासनम् इत्युक्ते रिमूव् इति अर्थः, निष्कासयतु इति। अतः बहिष्करोतु इति अपि एकं पदम् अस्ति इति मन्ये। बहिः करोतु इत्युक्ते किं, बहिः प्रेषयतु इति एव अर्थः। बहिष्करोतु अथवा किं प्रेषयतु, राज्यतः प्रेषयतु अथवा निष्कासयतु, किमपि भवतु। व्यवहारसंस्कृतम् इति कारणेन किमपि भवतु, चिन्ता नास्ति। रामायणे विवासयामास इति एकं पदं भवति। संक्षेपरामायणं यदा पठामः तदा रामं विवासयामास इति। विवासनं कृतवान्, विवासनम् इत्युक्ते अपि एक्सैल् इति एव अर्थः। विवासनं, असमञ्जस्य विवासनं करोतु, विवासनं करोतु, दन्तदानं करोतु, एवं भवति चेत् पूर्वपदं षष्ठी भवति। असमञ्जस्य विवासनं करोतु, नो चेत् असमञ्जं तत्र विवासनम् अस्ति किल, तस्य क्रियापदं किम् इति न जानीमः। सो विवासयतु इति पदम् अस्ति चेत् तादृशं। सो केवलं क्रियापदम् अस्ति चेत् द्वितीया विभक्तिः, क्रियापदं नास्ति अन्यरूपमेव अस्ति चेत् करोतु इति कृत्वा पूर्वं षष्ठी कुर्मः। तदेव विषयद्वयं केवलं वदामि, पर्याप्तम्। इदानीं कथां पश्यामः। भवान् भवतः पुत्रं राज्यतः निष्कासयतु, तदेव अहं टिप्पण्यां पुस्तके लिखितवान्, निष्कासयतु इति। सगरः सचिवानां निर्णयम् अङ्गीकृतवान्। सचिवाः बहुवचनं, सचिवानां निर्णयं यत् ते डिसैड् कृतवन्तः, डिसिशन् अङ्गीकृतवान्, स्वस्य पुत्रम् असमञ्जं राज्यात् निष्कासितवान्। अहो न्याये नृपस्य श्रद्धा। दुष्टः, अतः उत्तमं न्यायं कृतवान्। अहो न्याये नृपस्य श्रद्धा। यत् केवलं कथारूपेण पठामः, किन्तु तत् तस्य मनसि किं किं चिन्तनानि भवन्ति, कानि कानि चिन्तनानि भवन्ति इति चिन्तनीयम् अस्माभिः। पुत्रः अयोग्यः अस्ति चेत् वयं किं कुर्मः, कथञ्चित् काम्प्रमैस् कुर्मः सामान्यलोकेषु, तदेव विषयः। अस्तु, पुनः वदामि। सचिवाः उक्तवन्तः, भवान् भवतः पुत्रं राज्यतः निष्कासयतु इति। सचिवः सगरः सचिवानां निर्णयम् अङ्गीकृतवान्। सगरः स्वस्य पुत्रम् असमञ्जं, स्वस्य पुत्रमेव पर्याप्तं, स्वस्य पुत्रं पुनः असमञ्जं, नो चेत् स्वस्य पुत्रं दुष्टम् असमञ्जं, तदपि वक्तुं शक्यते। दुष्टम् असमञ्जं राज्यात् अथवा राज्यतः निष्कासितवान्। अहो न्याये नृपस्य श्रद्धा। अहो न्याये नृपस्य श्रद्धा। इतोपि एकवाक्यं लिखितवान्। अतः एव सज्जनाः वदन्ति, उत्तमाः वदन्ति, सज्जनाः वदन्ति, त्यजेत् एकं कुलस्यार्थे इति। एककुलस्य रक्षणार्थं, कुलम् इति अत्र राजवंशः अस्ति किल, तस्य रक्षणार्थं एकस्य मनुष्यस्य त्यागं करोतु, नो चेत् रेवल्यूशन् भवति। तादृशं त्यजेत् एकं कुलस्यार्थे इति। अतः एव सज्जनाः वदन्ति, त्यजेत् एकं
कुलस्यार्थे त्यजेत् इत्युक्ते त्यागं करणीयं त्यागः करणीयः इति अर्थे अर्थः भवति। इदानीं मिहिर् महोदय अहं वदामि भवान् कृपया अनुवदतु। ते उक्तवन्तः ते उक्तवन्तः भवान् भवतः पुत्रं राज्यतः निष्कासयतु इति। भवान् भवतः पुत्रं राज्यतः निष्कासयतु इति। निष्कासयतु इति। सगरः सचिवानां निर्णयम् अङ्गीकृतवान्। सगरः सचिवानां निर्णयम् अङ्गीकृतवान्। सगरः स्वस्य पुत्रम् असमञ्जं राज्यात् निष्कासितवान्। सगरः स्वस्य पुत्रम् असमञ्जं राज्यात् बहिः निष्कासितवान्। राज्यात् निष्कासितवान् एव पर्याप्तं। राज्यात् निष्कासितवान्। निष्कासितवान्। अहो न्याये नृपस्य श्रद्धा। अहो न्याये नृपस्य श्रद्धा। अतः एव सज्जनाः वदन्ति अतः एव सज्जनाः वदन्ति त्यजेत् एकं कुलस्यार्थे इति। त्यजेत् एकं कुलस्यार्थे इति। उत्तमं सम्यक्। अग्रे सुधा महोदय अहं वदामि कृपया अनुवदतु। आम्। सचिवाः उक्तवन्तः सचिवाः उक्तवन्तः भवान् भवतः पुत्रं राज्यतः निष्कासयतु इति। भवान् भवतः पुत्रं राज्यतः निष्कासयतु इति। सगरः सचिवानां निर्णयम् अङ्गीकृतवान्। सगरः सचिवानां निर्णयम् अङ्गीकृतवान्। सगरः स्वस्य पुत्रम् असमञ्जं राज्यतः निष्कासितवान्। सगरः स्वस्य पुत्रम् असमञ्जं राज्यतः निष्कासितवान्। अहो न्याये नृपस्य श्रद्धा। अहो न्याये नृपस्य श्रद्धा। अतः एव सज्जनाः वदन्ति अतः एव सज्जनाः वदन्ति त्यजेत् एकं कुलस्यार्थे इति। त्यजेत् एकं कुलस्यार्थे इति। उत्तमं सम्यक्। लक्ष्मी महोदय वक्तुं शक्नोति वा? प्रयत्नं करोमि। सज्जन सचिवाः सचिवाः उक्तवन्तः भवान् भवतः पुत्रं निष्कासयतु राज्यतः निष्कासयतु इति। सगरः सचिवाः निर्णयम् अङ्गीकृतवान्। सः तस्य पुत्रम् असमञ्जं राज्यतः निष्कासितवान्। अहो न्याये नृपस्य श्रद्धा। अतः एव सज्जनाः उक्तवन्तः त्यजेत् एकं कुलस्यार्थे इति। उत्तमम्। एकं सुभाषितमस्ति, त्यजेदेकं कुलस्यार्थे ग्रामस्यार्थे कुलं त्यजेत्, ग्रामं जनपदस्यार्थे आत्मार्थं पृथिवीं त्यजेत् इति सुभाषितं। तस्य प्रथमपादं मात्रम् अत्र कथायां तथा एव पुस्तके तथा एव अस्ति। अस्तु, उत्तमं। तत्र सचिवानां निर्णयं, सचिवाः निर्णयं, सचिवानां निर्णयम्। अस्तु, उत्तमम्।
मैथिली महोदय वक्तुं शक्नोति वा? प्रयत्नं करोमि महोदय। हा। सचिवाः सगरम् उक्तवन्तः भवान् भवतः पुत्रं राज्यतः निष्कासयतु इति। सगरः सचिवानां निर्णयम् अङ्गीकृतवान्। स्वस्य पुत्रम् असमञ्जं राज्यतः निष्कासितवान्। अहो न्याये नृपस्य श्रद्धा। अतः एव सज्जनाः वदन्ति त्यजेत् एकं कुलस्यार्थे इति। उत्तमं। सम्यक् सम्यक्। अस्तु, धन्यवादः। स्वागतं। द्वितीयार्धं कोऽपि वक्तुं शक्नोति वा? अनुच्छेदद्वयमपि मिलित्वा निधि महोदय प्रयत्नं करोति वा? आं महोदय। हा, नगरस्य जनाः दुःखिताः अभवन्। ते सगरस्य समीपं गतवन्तः। ते सगरम् उक्तवन्तः ते असमञ्जस्य विषयं सगरम् उक्तवन्तः। सगरः तस्य सचिवान् आहूतवान्। पुत्रस्य विषयम् उक्तवान् च। इदानीं किं करणीयम् इति सः सचिवान् पृष्टवान्। सचिवाः तम् उक्तवन्तः भवान् भवतः पुत्रं राज्यतः निष्कासयतु। सगरः सचिवानां निर्णयम् अङ्गीकृतवान्। सः तं पुत्रम् असमञ्जं राज्यतः निष्कासितवान्। अहो न्याये नृपस्य श्रद्धा। अतः एव सज्जनाः वदन्ति त्यजेत् एकं कुलस्यार्थे इति। उत्तमं, सम्यक्। अग्रिमकथां पश्यामः। भवती वक्तुं शक्नोति वा? इच्छति वा? अस्तु, वदतु। जनाः दुःखिताः अभवन्। ते महाराजस्य समीपं गतवन्तः। ते असमञ्जस्य दुराचारम् उक्तवन्तः। महाराजः सचिवान् आहूतवान्। पुत्रस्य विषयम् उक्तवान्। सगरः सः सचिवान् पृष्टवान् इदानीं मया किं करणीयम् इति। सचिवः उक्तवन्तः भवान् भवतः पुत्रम् असमञ्जं राज्यतः निष्कासयतु इति। महाराजसागरः सचिवान् निर्णयम् अङ्गीकृतवान्। पुत्रम् असमञ्जं राज्यतः निष्कासितवान्। अहो न्याये नृपस्य श्रद्धा। अतः सज्जनाः वदन्ति त्यजेते एकं कुलस्यार्थः इति। अस्तु, त्यजेत् एकं कुलस्यार्थे।
अस्तु उत्तमं किन्तु भवत्याः समीपे हार्ड कॉपी अस्ति वा मेटीरियल् नै नास्ति I have I was by hearting the story. पूर्वमेव पठितवती Uh-huh. अस्तु उत्तमं सम्यक् भवतु सम्यक् अस्तु अस्तु सम्यक् I read 4 or 5 times. I prepared for पूर्वमेव today. वर्गात् पूर्वमेव पठितवती अस्तु तथा करोतु वर्गे शृणोतु अनन्तरं पुनः पुनः पठतु तद् इतोपि सरलाय भवति वर्गम् आगत्य पठित्वा अनन्तरं टिप्पणीं नोट्स् पश्यति चेत् इतोपि सरलं भवति एतत् भवती रिवर्स् करोति भवतु चिन्ता नास्ति अस्तु उत्तमं सम्यक् अस्तु अग्रे अग्रिमां कथां पश्यामः किं भवति कथायाः नाम न स्मरामि कथायाः नाम साधूनां जीवनं साधूनां षष्ठी बहुवचनं साधूनां जीवनं कथमस्ति इति एक उदाहरणं गंगा नदी अस्ति गंगा नदी तस्याः तीरे तस्याः तडागे तीरे एकः साधुः आसीत् गंगा नद्याः तीरे नो चेत् गंगा तीरे भवतु गंगा इत्युक्ते गंगा नदी एव गंगा तीरे एकः साधुः आसीत् सः साधुः चेत् किं साधुः चेत् जपं करोति ध्यानं करोति किमपि करोति सः उत्तमः भवति किल सः उदारपुरुषः आसीत् उदार इत्युक्ते विशालमनस्कः उदार इत्युक्ते विशालमनस्कः जनरस् इति अर्थे सः उदारपुरुषः आसीत् एकः अपकारं करोति चेत् अपि तस्य कृते उपकारं करोति अपकारम् इत्युक्ते कुकार्यं दुष्टकार्यं करोति चेत् अपि तस्य कृते किं साहाय्यं करोति एकः अपकारं करोति चेत् अपि तस्य कृते उपकारं करोति तादृशः उत्तमः इति अर्थे एकदिनं सः स्नानार्थं नदीं गतवान् एकदिनं सः स्नानार्थं नदीं गतवान् पर्याप्तं गंगातीरे एकः साधुः आसीत् अथवा वसति स्म सः उदारपुरुषः आसीत् यः एकः इति स्थाने यः अपकारं करोति तस्य कृते अपि सः उपकारं करोति यः अपकारं करोति तस्य कृते अपि एषः साधुः उपकारं करोति एकदिनं सः स्नानार्थं नदीं गतवान् चत्वारि वाक्यानि एव इदानीं गायत्री महोदय अहं वदामि भवती कृपया अनुवदतु गंगातीरे एकः साधुः वसति स्म गंगातीरे एकः साधुः वसति स्म सः उदारपुरुषः आसीत् सः उदारपुरुषः आसीत् यः अपकारं करोति तस्य कृते अपि एषः उपकारं करोति यः अपकारं करोति तस्य कृते अपि सः उपकारं करोति सः अथवा एषः अथवा साधुः किमपि भवतु अस्तु एकदिनं सः स्नानार्थं नदीं गतवान् एकदिनं सः स्नानार्थं नदीं गतवान् उत्तमं सम्यक् अग्रे स्वधा अस्ति वा स्वधा बालिका आम् अस्मि वदामि भवती अनुवदतु गंगातीरे एकः साधुः आसीत्
गङ्गातीरे एकः साधुः आसीत्। सः उदारपुरुषः आसीत्। सः उदारपुरुषः आसीत्। यः अपकारं करोति तस्य कृते अपि एषः उपकारं करोति। यः अपकारं करोति तस्य कृते अपि एषः उपकारं करोति। उत्तमम्। एकदिनं सः स्नानार्थं नदीं गतवान्। एकदिनं सः स्नानार्थं नदीं गतवान्। उत्तमं, सम्यक्। इदानीं सुधा महोदय वक्तुं शक्नोति वा? आम्, गङ्गातीरे एकः साधुः वसति। सः उदारपुरुषः आसीत्। यः अपकारं करोति तस्य कृते अपि एषः उपकारं करोति। एकदिनं साधुः नदीं स्नानार्थं नदीं गतवान्। भवतु, गच्छति, गतवान्, सम्पूर्णं वर्तमानम् अथवा सम्पूर्णं भूतकालम्। अस्तु, रघु महोदय भवान् वक्तुं शक्नोति वा? महोदय, गङ्गातीरे एकः साधुः वसति स्म। सः उदारपुरुषः आसीत्। यः अपकारं करोति तस्य कृते अपि एषः उपकारं करोति। एकदिनं साधुः स्नानार्थं नदीं गतवान्। उत्तमं, सम्यक्। अग्रे गङ्गाप्रवाहे इत्युक्ते प्रवाहे भवतु, जलप्रवाहे, जलस्य प्रवाहः फ्लो भवति। जलप्रवाहे एकः वृश्चिकः आगतवान्। जलप्रवाहे एकः वृश्चिकः आगतवान्। सः कम्पते इत्युक्ते ट्रिम्बल् करोति। जले सः कम्पते स्म भवतु। सः कम्पते स्म। कः? वृश्चिकः। जलप्रवाहे एकः वृश्चिकः आगतवान्। सः जले कम्पते। इदानीं साधुः वृश्चिकं दृष्टवान्। साधुः वृश्चिकं हस्तेन गृहीतवान्। नद्याः तीरे स्थापयितुं प्रयत्नं कृतवान्। गंगा नद्याः तीरे वृश्चिकं स्थापयितुं सः प्रयत्नं कृतवान्। किन्तु वृश्चिकः साधोः हस्तं दष्टवान्। दशति स्म। किन्तु वृश्चिकः साधोः हस्तं दशति स्म। अत्र साधोः इति अस्ति। साधुः उकारान्तः भवति। उकारान्तशब्दः चेत् किञ्चित् कठिनं भवति। अतः वयं किं कुर्मः? साधु महोदयः इति कुर्मः। तदा पुल्लिङ्गः, तदा अकारान्तः भवति। साधु महोदयस्य हस्तं दशति स्म। गङ्गानद्याः तीरे स्थापयितुं प्रयत्नं कृतवान्। किन्तु वृश्चिकः साधु महोदयस्य हस्तं दशति स्म। साधुः वृश्चिकं त्यक्तवान्। वृश्चिकः जले पतितवान्। तावदेव विषयः। पुनः वदामि, जलप्रवाहे वृश्चिकः आगतवान्। सः कम्पते स्म। साधुः वृश्चिकं दृष्टवान्। साधुः वृश्चिकं गृहीतवान्। साधुः नद्याः तीरे वृश्चिकं स्थापयितुं प्रयत्नं कृतवान्। किन्तु वृश्चिकः साधु महोदयस्य हस्तं दष्टवान्।
साधुः वृश्चिकं त्यक्तवान्, वृश्चिकः जले पतितवान्। तावदेव विषयः, एक फ्लो भवति। इदानीं मिहिर् महोदय अहं वदामि, भवान् कृपया अनुवदतु। जलप्रवाहे एकः वृश्चिकः आगतवान्। जलप्रवाहे एकः वृश्चिकः आगतवान्। सः कम्पते स्म। सः कम्पते स्म। ओके, उत्तमम्। साधुः वृश्चिकं दृष्टवान्। साधुः वृश्चिकं दृष्टवान्। साधुः वृश्चिकं गृहीतवान्। साधुः वृश्चिकं गृहीतवान्। गृहीतवान् इत्युक्ते किं? साधुः हस्तेन गृहीतवान् अपि शुद्धमेव, गृहीतवान्। नद्याः तीरे स्थापयितुं प्रयत्नं कृतवान्। नद्याः तीरे स्थापयितुं प्रयत्नं कृतवान्। किन्तु वृश्चिकः साधुमहोदयस्य हस्तं दशति स्म। किन्तु वृश्चिकः साधुमहोदयस्य हस्तं एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दशति स्म। दशति स्म। उत्तमं, दशति स्म। साधुः वृश्चिकं त्यक्तवान्। साधुः वृश्चिकं त्यक्तवान्। वृश्चिकः जले पतितवान्। वृश्चिकः जले पतितवान्। उत्तमं, सम्यक्। अन्य कोऽपि? लक्ष्मी महोदय, वदामि। I have a quick question. Is it त्यक्तवान् or व्यक्तवान्? त्यक्तवान्, त्यक्तवान्। त्यक्तवान्। त्यागः अस्ति, त्यागः, तस्य अन्यत् रूपम् इति चिन्तयतु। त्यक्तवान्। THYA एवं KTH एवं भवति। अस्तु। लक्ष्मी महोदय, वदामि, भवती अनुवदतु। जलप्रवाहे एकः वृश्चिकः आगतवान्। जलप्रवाहे एकः वृश्चिकः आगतवान्। सः जले कम्पते स्म। सः जले कम्पते स्म। साधुः वृश्चिकं दृष्टवान्। साधुः वृश्चिकं दृष्टवान्। साधुः हस्तेन वृश्चिकं गृहीतवान्। साधुः हस्तेन वृश्चिकं गृहीतवान्। साधुः वृश्चिकं नद्याः तीरे स्थापयितुं प्रयत्नं कृतवान्। साधुः नद्याः तीरे वृश्चिकं स्थापयितुं प्रयत्नं कृतवान्। किन्तु वृश्चिकः साधुमहोदयस्य हस्तं दष्टवान्। किन्तु वृश्चिकः साधुमहोदयस्य हस्तं दष्टवान्। साधुः वृश्चिकं त्यक्तवान्। साधुः वृश्चिकं त्यक्तवान्। वृश्चिकः जले पतितवान्। वृश्चिकः जले पतितवान्। उत्तमम्। इदानीं कोऽपि वक्तुं शक्नोति वा? निधि अहं महोदय, वदामि। सुधा महोदय, वदतु। नदीतीरे नदी प्रवाहे एकः वृश्चिकः आगतवान्। साधुः वृश्चिकः कम्पते स्म। साधुः वृश्चिकं दृष्टवान्। साधुः हस्तेन वृश्चिकः गृहीतवान्। नदीतीरे स्थापयितुं प्रयत्नं कृतवान्। किन्तु वृश्चिकः साधुमहोदयस्य हस्तं दष्टवान्। साधुः वृश्चिकं त्यक्तवान्। वृश्चिकः जले पतितवान्।
उत्तमं सम्यक् साधुः हस्तेन वृश्चिकं गृहीतवान् वृश्चिकः गृहीतवान् वृश्चिकं वृश्चिकं उत्तमं सम्यक् अस्तु वयम् अग्रे गच्छामः सरलमेव एतदेव पुनः कथायां पुनः वदामः पुनः साधुः वृश्चिकं गृहीतवान् नद्याः तीरे स्थापयितुं प्रयत्नं कृतवान् किन्तु वृश्चिकः साधुमहोदयस्य हस्तं दष्टवान् साधुः वृश्चिकं त्यक्तवान् वृश्चिकः जले पतितवान् एतत् पुनः एकवारं वयं वदामः अग्रे Tam, you can use tam tyaktavan, sadhuhu, tam tyaktavan. तं त्यक्तवान् एवम् अनेकवारं भवति बहुवारम् अथवा अनेकवारम् एवम् अनेकवारं भवति नद्याः तीरे एकः पुरुषः एकः मनुष्यः अथवा पुरुषः अथवा एकः बालकः भवतु एकः युवकः एतत् दृश्यं दृष्टवान् दृश्यम् इति पदमस्ति बैकग्राउंड नाइस् अधिकः अस्ति अहमेव मम वीत्यामेव शब्दः भवति अड्जस्ट् कुर्मः अन्य मार्गः नास्ति अस्तु नद्याः तीरे एकः पुरुषः एतत् दृश्यं दृष्टवान् दृश्यं सीन् दृष्टवान् सः साधुमहोदयम् उक्तवान् महोदय एषः वृश्चिकः दुष्टः अथवा नीचः अथवा क्षुद्रः इति अपि एकः नीचः इति एव अर्थः क्षुद्रः अथवा नीचः अथवा दुष्टः एषः वृश्चिकः दुष्टः सः भवतः हस्तं दशति पर्याप्तं पुनः वदामि एवम् अनेकवारं भवति नदीतीरे एकः पुरुषः एतत् दृश्यं दृष्टवान् सः साधुमहोदयम् उक्तवान् महोदय एषः वृश्चिकः दुष्टः एषः पुनः भवतः हस्तं दशति भवान् तं त्यजतु इति अर्थम् अवगच्छामः किन्तु तत्र वाक्यानि अग्रे योजितवान् एतदेव स्पष्टं भवति पुनः दशति अतः भवान् तं त्यजतु इति इदानीं महोदय पुनः मुहुर् समानमा मुहुर्मुहुः तदपि समानमेव धन्यवादः सम्यक् किन्तु पुनः इति एव प्रसिद्धं पदम् अस्ति इदानीं निधि महोदय वदामि भवती अनुवदतु एवम् अनेकवारं भवति नदीतीरे एकः पुरुषः एतत् दृश्यं दृष्टवान् सः साधुमहोदयम् उक्तवान् महोदय एषः वृश्चिकः दुष्टः सः पुनः भवतः हस्तं दशति भवान् तं त्यजतु इति उत्तमं सम्यक् स्वधा अस्ति वा स्वधा बालिका वदामि भवती अनुवदतु
एवम् अनेकवारं भवति। एवम् अनेकवारं भवति। नदीतीरे एकः पुरुषः एतत् दृश्यं दृष्टवान्। नदीतीरे एकः पुरुषः एतत् दृष्टवान्। दृष्टवान् दृश्यं दृश्यं दृश्यमिति एक चलनचित्रस्य नाम अस्ति। मलयाळ चलनचित्रं दृश्यम् इति। तमिळ् मध्ये पापनासम् इति आसीत्। हिंदी मध्ये अपि तस्य अन्यत् नाम आसीत्, न स्मरामि। दृश्यम् एक सीन् दृष्टवान्। सः साधु महोदयम् उक्तवान्। सः साधु महोदयम् उक्तवान्। महोदय एषः वृश्चिकः दुष्टः। महोदय एषः वृश्चिकः दुष्टः। सः ओके एषः पुनः पुनः भवन्तं दशति। एषः पुनः पुनः भवन्तं दशति। भवान् तं त्यजतु इति। भवान् त्वं त्यजतु। भवान् तं त्यजतु, तं त्यजतु इति। अस्तु, उत्तमं, सम्यक्। अस्तु, अभवत् वा? अभवत्। अस्तु, अग्रे गच्छामः। कोऽपि वदतु। मैथिली महोदय भवती वदतु। एवम् अनेकवारं भवति। नद्याः तीरे एकः पुरुषः एतत् दृश्यं दृष्टवान्। सः महोदयम् उक्तवान्, महोदय एषः वृश्चिकः दुष्टः। सः पुनः पुनः भवतः हस्तं दशति। भवान् तं त्यजतु इति। उत्तमं, सम्यक्। गायत्री महोदय भवती वदति वा? गायत्री महोदय अस्ति वा? अहं वदामि। एवम् अनेकवारं साधुः कृतवान्। नदीतीरे एकः मनुष्यः तत् दृश्यं दृष्टवान्। सः उक्तवान्, साधु महोदय एषः वृश्चिकः दुष्टः। सः पुनः पुनः भवतः हस्तं दशति। वृश्चिकं त्यजतु इति। सम्यक्, उत्तमम्। अस्तु, अग्रे अन्तिमं। साधुः तं पुरुषम् उक्तवान्। साधुः तं पुरुषम् उक्तवान्, वृश्चिकस्य स्वभावः। स्वभावः पुल्लिङ्गपदं, प्रथमाविभक्ति स्वभावः। वृश्चिकस्य स्वभावः दशनं। दशनं पठनं, लेखनं, खादनं तथा दशनं। दशनम् अपि शुद्धं, दंशनम् अपि शुद्धं। दंशनम् अपि शुद्धं, दशनम् अपि शुद्धं। यत् इच्छन्ति तद् तस्य उपयोगं कुर्वन्तु। वृश्चिकस्य स्वभावः दशनं। सः स्वस्य स्वभावं न त्यजति। तस्य नेचर बैटिंग। सः स्वस्य स्वभावं न त्यजति। अहं मनुष्यः अस्मि। अहं मनुष्यः अस्मि। परोपकारः मम स्वभावः। पर उपकारः अन्येषां साहाय्यं। परोपकारः मम स्वभावः। अहं कथं
मम स्वभावं त्यजामि इति। अहं कथं मम स्वभावं त्यजामि इति। त्यजामि पुनः वदामि। साधुः पुरुषम् उक्तवान् वृश्चिकस्य स्वभावः दशनम्। वृश्चिकस्य स्वभावः दशनम्। सः स्वस्य स्वभावं न त्यजति। अहं मनुष्यः अस्मि। मम स्वभावः परोपकारः। मनुष्यस्य स्वभावः परोपकारः। अहं कथं मम स्वभावं त्यजामि इति। तावदेव। किञ्चित् कष्टं भवति, पश्यामः। रघु महोदय, अहं वदामि, कृपया भवान् अनुवदतु। साधुः तं पुरुषम् उक्तवान् साधुः तं पुरुषम् उक्तवान् वृश्चिकस्य स्वभावः दशनम्। वृश्चिकस्य स्वभावः दशनम्। सः स्वस्य स्वभावं न त्यजति। सः स्वस्य स्वभावं न त्यजति। अहं मनुष्यः अस्मि। अहं मनुष्यः अस्मि। मनुष्यस्य स्वभावः परोपकारः। मनुष्यस्य स्वभावः परोपकारः। अहं कथं परोपकारस्वभावं त्यजामि इति। अहं कथं परोपकारस्वभावं त्यजामि इति। उत्तमं, सम्यक्, उत्तमम्। अग्रे सुधा महोदय, अहं वदामि, भवती अनुवदतु। साधुः पुरुषम् उक्तवान् साधुः पुरुषम् उक्तवान् वृश्चिकस्य स्वभावः दशनम्। वृश्चिकस्य स्वभावः दंशनम्। सः स्वस्य स्वभावं न त्यजति। सः स्वस्य स्वभावं न त्यजति। अहं मनुष्यः अस्मि। अहं मनुष्यः अस्मि। मनुष्यस्य स्वभावः परोपकारः। मनुष्यस्य स्वभावः परोपकारः। अहं कथं परोपकारस्वभावं त्यजामि इति। अहं कथं परोपकारस्वभावं त्यजामि इति। उत्तमं, सम्यक्। समयः भवति, अतः अत्र वयम् एतत् स्थगयामः। वयं विष्णुसहस्रनामं नाम प्रति गच्छामः। भवतु, यः वक्तुम् इच्छति कृपया नाम, यः अथवा या नाम ददातु। मिहिर् महोदय, भवतु। अस्तु, वयं कुत्र स्मः इत्युक्ते घबस्ति एतत् 52तमः श्लोकः। भवतु, वदामि, अनन्तरम् अन्म्यूट् करोतु। इदानीं शृणोतु। घब चतुर्थ भ, गभस्ति नेमिः सत्त्वस्थः। अत्र तकारद्वयमस्ति, सत्त्वस्थः इति। गभस्ति नेमिस्, गभस्ति नेमिस् पुनः स, तो इस् स भवति, इत् वा भवति। गभस्ति नेमिस् सत्त्वस्थः सिंहो भूतमहेश्वरः। सिंहो, अत्रापि सिंह इति मकारः नास्ति, सिंहो इति एव भवति, मकारः इव भवति। चिन्ता नास्ति, सिंहो इति अपि चिन्ता। सिंहो भूतमहेश्वरः आदिदेवो महादेवः देवेशो देवभृद्, चतुर्थः देवभृद्गुरुः, देवभृद्गुरुः। एक्चुअली देवभृत् एव तकारः प्रथमतः एव, गुरुः इति अस्ति इति कारणेन तकारः दकारः अभवत्, प्रथमतः तृतीयदा अभवत्, देवभृद्गुरुः। किञ्चित् सरलं, द्वितीयार्धं सरलं,
तस्मात् किञ्चित् प्रयत्नं कुर्मः। अहं वदामि, भवान् अनुवदतु। गभस्तिनेमिः सत्त्वस्थः। गभस्तिनेमिः सत्त्वस्थः। उत्तमम्। गभस्तिनेमिः सत्त्वस्थः। गभस्तिनेमिः सत्त्वस्थः। सिंहो भूतमहेश्वरः। सिंहो भूतमहेश्वरः। सिंहो भूतमहेश्वरः। सिंहो भूतमहेश्वरः। गभस्तिनेमिः सत्त्वस्थः। गभस्तिनेमिः सत्त्वस्थः। सिंहो भूतमहेश्वरः। सिंहो भूतमहेश्वरः। आदिदेवो महादेवः। आदिदेवो महादेवः। आदिदेवो महादेवः। आदिदेवो महादेवः। देवेशो देवभृद्गुरुः। देवेशो देवभृद्गुरुः। देवेशो देवभृद्गुरुः। देवेशो देवभृद्गुरुः। आदिदेवो महादेवः। आदिदेवो महादेवः। देवेशो देवभृद्गुरुः। देवेशो देवभृद्गुरुः। गभस्तिनेमिः सत्त्वस्थः। गभस्तिनेमिः सत्त्वस्थः। सिंहो भूतमहेश्वरः। सिंहो भूतमहेश्वरः। आदिदेवो महादेवः। आदिदेवो महादेवः। देवेशो देवभृद्गुरुः। देवेशो देवभृद्गुरुः। उत्तमम्। अग्रिमश्लोकं पश्यामः। भवान् म्यूट् करोतु, अनन्तरम्। उत्तरो गोपतिः गोप्ता। गोपतिः तदेव गोपतिर् इति अभवत्। गोपतिर्गोप्ता। ज्ञानगम्यः पुरातनः। शरीरभूतभृत्। शरीरभूतभृत् अत्रापि तकारः एव, पुनः भोक्ता इति आगतम्, अतः भृद् इति अभवत्। शरीरभूतभृत् भोक्ता पदद्वयं तत्र। कपीन्द्रो भूरिदक्षिणः। कपीन्द्रो भूरिदक्षिणः। शरीरभूतभृद्भोक्ता। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। तत्र भकारः त्रिवारम् आगतं भवति। किञ्चित् सरलमेव। अहं वदामि, भवान् अनुवदतु। उत्तरो गोपतिर्गोप्ता। उत्तरो गोपतिर्गोप्ता। उत्तरो गोपतिर्गोप्ता। उत्तरो गोपतिर्गोप्ता। गोपतिर्न गोपतिरेव, गोपतिर्गोप्ता। ज्ञानगम्यः पुरातनः। ज्ञानगम्यः पुरातनः। ज्ञानगम्यः पुरातनः। ज्ञानगम्यः पुरातनः। उत्तरो गोपतिर्गोप्ता। उत्तरो गोपतिर्गोप्ता। ज्ञानगम्यः पुरातनः। ज्ञानगम्यः पुरातनः। शरीरभूतभृद्भोक्ता। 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 शरीरभूतभृद्भोक्ता।
भृद्भोक्ता कपीन्द्रो भूरि दक्षिणः कपीन्द्रो भूरि दक्षिणः कपीन्द्रो भूरि दक्षिणः कपीन्द्रो भूरि दक्षिणः शरीरभूतभृद्भोक्ता शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः कपीन्द्रो भूरि दक्षिणः उत्तरो गोपतिर्गोप्ता उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः कपीन्द्रो भूरि दक्षिणः अस्तु वयम् अत्र स्थगयामः अग्रिमवर्गे श्लोकत्रयं एतव प्रतिवर्गं वदामि भवतु शान्तिमन्त्रम् उक्त्वा समापयामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः अस्तु शुभरात्रिः परश्वः मिलामः एकक्षणम् अहं वीडियो रेकार्डिंग आवश्यकं चेत् स्थगयतु